हर हर महादेव। नमस्ते दोस्तों, स्पार्कलिंग गोल्डन ओशन में आपका दिल से स्वागत है। आज हम बात करेंगे इंस्टेंट अट्रैक्शन मोहिनी मंत्र के बारे में। ये मंत्र आपके चारों ओर एक सुनहरी और चुंबकीय ऊर्जा माने के ऑरा बनाता है। इसे करने से आपकी वाणी और व्यक्तित्व में एक सम्मोहन पैदा होता है, जिससे लोग आपकी ओर खींचे चले आते हैं। चाहे इंटरव्यू हो, ऑफिस हो या सामाजिक जीवन, हर जगह आपको सम्मान और प्रेम मिलने लगता है। इस मंत्र को करने का सबसे उत्तम समय ब्रह्म मुहूर्त जैसे कि सुबह 4 से 6 बजे का है। यदि सुबह संभव ना हो सके तो रात को सोने से ठीक पहले इसे सुने या जप कर सकते हैं। एक शांत जगह पर बैठें और अपनी आंखें बंद करें और कल्पना करें कि ब्रह्मांड की सुनहरी रोशनी आपके भीतर समा रही है। आगे बढ़ने से पहले अगर आप अपनी ज़िंदगी में सकारात्मक बदलाव चाहते हैं तो हमारे चैनल स्पार्कलिंग गोल्डन ओशन को अभी सब्सक्राइब करें और बेल आइकन दबाइए ताकि आप कोई भी दिव्य मंत्र मिस ना करें। चलिए मंत्रों को उच्चारण करना शुरुआत करते हैं। ओम नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत् तत् मोहयतु स्वाहा। ओम नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत् तत् मोहयतु स्वाहा। ओम नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत् तत् मोहयतु स्वाहा। ओम नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत् तत् मोहयतु स्वाहा। ओम नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत् तत् मोहयतु स्वाहा। ओम नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत् तत् मोहयतु स्वाहा। ओम नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत् तत् मोहयतु स्वाहा। ओम नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत् तत् मोहयतु स्वाहा। ओम नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत् तत् मोहयतु स्वाहा। ओम नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत् तत् मोहयतु स्वाहा। ओम नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत् तत् मोहयतु स्वाहा। ओम नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत् तत् मोहयतु स्वाहा। ओम नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत् तत् मोहयतु स्वाहा। ओम नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत् तत् मोहयतु स्वाहा। ओम नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत् तत् मोहयतु स्वाहा। ओम नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत् तत् मोहयतु स्वाहा। ओम नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत् तत् मोहयतु स्वाहा। ओम नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत् तत् मोहयतु स्वाहा। ओम नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत् तत् मोहयतु स्वाहा। ओम नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत् तत् मोहयतु स्वाहा। ओम नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत् तत् मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय। यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय, यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय, यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय, यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय, यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय, यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय, यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय, यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय, यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय, यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय, यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय, यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय, यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय, यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय, यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय, यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय, यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय, यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय, यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय, यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय, यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय, यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय, यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय, यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय, यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय, यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय, यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय, यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय, यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय, यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय, यस्य यस्य दृश्यो भवामि, यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवामि यस्य यस्य मुखं पश्यति तत्तत् मोहयतु स्वाहा। जाप के बाद 2 मिनट शांत बैठें। इस वीडियो को लाइक करें और कमेंट में कृतज्ञता या धन्यवाद ज़रूर लिखें। शुभम भवतु। हर हर महादेव।